दशकं 57 प्रलम्बासुरवधः। रामः सखः क्वापि दिने कामदभगवन् गतो भवान् विपिनं सूनुभिरपि गोपानां धेनुभिरभिः संवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरकमागमो वटं क्रीडन् तावत्तावकनिधनस्पृहयालुर्गोपमूर्तिरदयालुः दैत्यः प्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यभिजानन्निव तेन समं निबद्धसौहर्दः वटनिकटे पटुपशुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्घं बलभद्रकं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगतम् अन्वमन्यथा भगवन् कल्पितविजेतृवहने समरे परयूथगं स्वदयिततरं श्रीदामानमधत्ताः पराजितो भक्तदासतां प्रथयन् एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु रामविजितः प्रलम्बो जहारतं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागात् यद्रूपात् स हि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या भृशदुष्टं सपदि पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलं मालिलिङ्गितः प्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेव मारचयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरेः क्लेशान् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।